हरिः ओं सुप्रभातं नमांसि। स्वस्ति सर्वेभ्यः। षड्विंशत्युत्तरद्विसहस्रतमे अब्दे जुलै मासस्य 21 दिनाङ्कः, कलियुगाब्दः अष्टाविंशत्युत्तर 1,000,500 श्रीपराभव नाम संवत्सरः, दक्षिणायनं, ग्रीष्मऋतुः, आषाढः मासः, सौरमानरीत्या कर्कमासस्य 5मं दिनं, शुक्लपक्षः, तिथिः अष्टमी, वासरः भौमवासरः, नक्षत्रं चित्रा, योगः सिद्धः, करणं विष्टिः, तदुपरि भवः। कालस्वरूपस्य भगवतो नारायणस्य परमानुग्रहेण सर्वेषाम् उद्दिष्टकार्यसिद्धिर्भवतु। सर्वेषाम् आयुरारोग्यसौख्यमस्तु। आरब्धकर्माणि शुभपर्यवसायिनी भवन्तु। सत्सङ्गप्राप्तिरस्तु। सर्वे देशसेवासन्नद्धाः, दीनानुकम्पायुक्ताः, दानशीलाः, धार्मिकाश्च सन्तु। शुभदिनम् इति गीर्वाणी।